देवीनारायणीयम् दशकम् 33 गौतमकथा। शक्रपुराजीवगणस्य कर्म दोषात् समापञ्चदश क्षमायाम् वृष्टिम् न चक्रे धरणी च शुष्क वापी तडागादिजलाशयासीत्। सस्यानि शुष्कानि खगान् मृगांश्च भुक्त्वा व्यतृप्ता क्षुधया तृषा च निपीडिता मर्त्यशवानि चाहो मर्त्या अनिष्टान्यपि भुञ्जते स्म। क्षुधार्दिता सर्वजना महापत् विमुक्तिकामा मिलिता कदाचित् तपोधनम् गौतममेत्य भक्त्या पृष्टा मुनिम् स्वागमयेतुमूचुः। विज्ञाय सर्वम् मुनिराट् कृपालुः सम्पूज्य गायत्र्यभिधाम् शिवे त्वाम् प्रसाद्य दृष्ट्वा च तवैव हस्ताल् लेभे नवम् कामदपात्रमेकम्। दुकूलसौवर्ण विभूषणान् वस्त्रादिगावो महिषादयश्च यद्यज्जनैरीप्सितमाशु तत्पात्रतो देवि समुद्बभूव। रोगो न दैन्यम् न भयम् न चैव जनामितो मोदकरा बभूवुः। ते गौतमस्योग्रतपप्रभावम् उच्चैर्जगुस्ताम् करुणार्द्रताम् च। एवम् समाद्वादश तत्र सर्वे निन्युक् कदाचिन्मिलितेषु तेषु श्रीनारदो देवि शशीव गायत्र्य आश्चर्यशक्तिम् प्रगृह्णन्नवाप। स पूजितस्तत्र निषण्ण उच्चैर्निवेद्यताम् गौतमकीर्तिलक्ष्मीम् सभासु शक्रादिसुरै प्रगीताम् जगाम सन्तो जगृषु कृतज्ञाः। कालेतराम् वृष्टिसमृद्धसस्याम् दृष्ट्वा जना गौतममानमन्तः आपृच्छ्यते स जनसङ्घपूता मुदा जवास्त्वस्वगृहाणि जग्मुः। दुःखानि मे सन्तु यतो मनो मे प्रतप्तसङ्घटितहेमशोभे विशुद्धमस्तु त्वयि बद्धरागो भवानि ते देवि नमोऽस्तु भूयः। श्रीमात्रे नमः।